ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवापाठावल्याः द्वितीयभागस्य षड्विंशः पाठः। षड्विंशः अकारान्तः पुल्लिङ्गः, षड्विंशशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः, पाठशब्दः प्रथमा विभक्तिः एकवचनं। षड्विंशः विशेषणं, पाठः विशेष्यः। षट् च विंशतिश्च षड्विंशतिः, षड्विंशतेः पूर्णः षड्विंशः। 26वां पाठ बुद्धचरितम् अकारान्तः नपुंसकलिङ्ग बुद्धचरितशब्दः प्रथमा विभक्तिः एकवचनं। बुद्धेन चरितं बुद्धचरितं, बुद्ध के द्वारा आचरण किया हुआ। 25 शतानि संवत्सराणां व्यतीतानि गौतमकुलोत्पन्नस्य सिद्धार्थस्य जन्मनः। 25 इकारान्तः स्त्रीलिङ्गः, पञ्चविंशतिशब्दः प्रथमा विभक्तिः एकवचनं। शतानि अकारान्तः नपुंसकलिङ्ग शतशब्दः प्रथमा विभक्तिः बहुवचनं। संवत्सराणाम् अकारान्तः पुल्लिङ्गः संवत्सरशब्दः षष्ठी विभक्तिः बहुवचनं। व्यतीतानि अकारान्तः नपुंसकलिङ्ग व्यतीतशब्दः प्रथमा विभक्तिः बहुवचनं। गौतमकुलोत्पन्नस्य अकारान्तः पुल्लिङ्गः गौतमकुलोत्पन्नशब्दः षष्ठी विभक्तिः एकवचनं। सिद्धार्थस्य अकारान्तः पुल्लिङ्गः सिद्धार्थशब्दः षष्ठी विभक्तिः एकवचनं। जन्मनः नकारान्तः पुल्लिङ्गः जन्मन् शब्दः षष्ठी विभक्तिः। नकारान्तः नपुंसकलिङ्ग जन्मन् शब्दः षष्ठी विभक्तिः एकवचनं। गौतमस्य कुलं गौतमकुलं, गौतमकुले उत्पन्नः गौतमकुलोत्पन्नः, तस्य गौतमकुलोत्पन्नस्य। गौतमकुल में उत्पन्न सिद्धार्थ के जन्म के 2500 साल व्यतीत हुए। भागीरथ्याः उत्तरे तीरे कपिलवस्तु नाम किमपि नगरमासीत्। भागीरथ्याः ईकारान्तः स्त्रीलिङ्गः भागीरथी शब्दः षष्ठी विभक्तिः एकवचनं। उत्तरे अकारान्तः नपुंसकलिङ्ग उत्तरशब्दः सप्तमी विभक्तिः एकवचनं। तीरे अकारान्तः नपुंसकलिङ्ग तीरशब्दः सप्तमी विभक्तिः एकवचनं। कपिलवस्तु उकारान्तः पुल्लिङ्गः कपिलवस्तुशब्दः प्रथमा विभक्तिः एकवचनं। नाम नकारान्तः नपुंसकलिङ्ग नामन् शब्दः प्रथमा विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः नगरम् अकारान्तः नपुंसकलिङ्ग नगरशब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। भागीरथी के उत्तर तट पर कपिलवस्तु नाम का कोई नगर था। तत्र नयेन राज्यमकरोत् शाक्यवंशोत्पन्नः शुद्धोदनः नाम नृपतिः। तत्र अव्ययः नयेन अकारान्तः पुल्लिङ्गः नयशब्दः तृतीया विभक्तिः एकवचनं। राज्यम् अकारान्तः नपुंसकलिङ्ग राज्यशब्दः द्वितीया विभक्तिः एकवचनम्। अकरोत् डुक्कनीयकरणे धातुः लङ्लकार प्रथमपुरुषः एकवचनं। शाक्यवंशोत्पन्नः अकारान्तः पुल्लिङ्गः शाक्यवंशोत्पन्नशब्दः प्रथमा विभक्तिः एकवचनं। शुद्धोदनः अकारान्तः पुल्लिङ्गः शुद्धोदनशब्दः प्रथमा विभक्तिः एकवचनं। नाम नकारान्तः नपुंसकलिङ्ग नामन् शब्दः प्रथमा विभक्तिः एकवचनं। नृपतिः इकारान्तः पुल्लिङ्गः नृपतिशब्दः प्रथमा विभक्तिः एकवचनं। शाक्यवंशोत्पन्नः विशेषणं, शुद्धोदनः विशेष्यः। शाक्यवंशे उत्पन्नः शाक्यवंशोत्पन्नः। नृन् पातीति नृपतिः। वहाँ पर शाक्यवंश में उत्पन्न शुद्धोदन नाम का राजा नीति से राज्य किया। तस्य सिद्धार्थो नाम पुत्ररत्नम् अजायत। तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं। सिद्धार्थः अकारान्तः पुल्लिङ्गः सिद्धार्थशब्दः प्रथमा विभक्तिः एकवचनं। नाम नकारान्तः नपुंसकलिङ्ग नामन् शब्दः प्रथमा विभक्तिः एकवचनं। पुत्ररत्नम् अकारान्तः पुल्लिङ्गः पुत्ररत्नशब्दः प्रथमा विभक्तिः एकवचनं। अजायत जनि प्रादुर्भावे धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। उसका सिद्धार्थ नाम का
पुत्र रत्न हुआ। स राजसूनुर्बहु सुवृत्तः विवेकशीलश्चासीत्। सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। राजसूनुः उकारान्तः पुल्लिंगः। राजसूनु शब्दः प्रथमा विभक्तिः एकवचनं। बहुसुवृत्तः अकारान्तः पुल्लिंगः। बहुसुवृत्तशब्दः प्रथमा विभक्तिः एकवचनं। विवेकशीलः अकारान्तः पुल्लिंगः। विवेकशीलशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं। सः बहुसुवृत्तः विवेकशीलः विशेषणानि। राजसूनुः विशेष्यः। राज्ञः सूनुः राजसूनुः। सुष्ठु वृत्तं यस्य सः सुवृत्तः। बहुचासो सुवृत्तश्च बहुसुवृत्तः। विवेकः शीलं यस्य सः विवेकशीलः। वह राजपुत्र अच्छे चरित्र वाला और विवेकशील था। धनुर्वेदं वेदविद्यां दंडनीतिं च असौ अध्येत। धनुर्वेदम् अकारान्तः पुल्लिंगः। धनुर्वेद शब्दः द्वितीया विभक्तिः एकवचनं। वेदविद्याम् आकारान्तः स्त्रीलिंगः। वेदविद्या शब्दः द्वितीया विभक्तिः एकवचनं। दंडनीतिम् इकारान्तः स्त्रीलिंगः। दंडनीति शब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः असौ सर्वनाम पुल्लिंग। अदस् शब्दः प्रथमा विभक्तिः एकवचनं। अध्ययित अधिपूर्वक इंग अध्ययने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। धनुंषि विद्यन्ते ज्ञायन्ते अनेन इति धनुर्वेदः। तं धनुर्वेदं। वेदस्य विद्या वेदविद्या तां वेदविद्यां। दण्डः नीयते अनया इति दण्डनीतिः। तां दण्डनीतिं। वह धनुर्वेद को वेदविद्या को और दंड नीति को पढ़ा। परम एतेषु विषयेषु प्रयतमा तस्याध्यात्म विद्या। परम अव्ययः एतेषु सर्वनाम पुल्लिंग एतत् शब्दः सप्तमी विभक्तिः बहुवचनं। विषयेषु अकारान्तः पुल्लिंगः। विषय शब्दः सप्तमी विभक्तिः एकवचनं सप्तमी विभक्तिः बहुवचनं। प्रियतमा आकारान्तः स्त्रीलिंगः। प्रियतमा शब्दः प्रथमा विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिंग तत् शब्दः षष्ठी विभक्तिः एकवचनं। अध्यात्म विद्या आकारान्तः स्त्रीलिंगः। अध्यात्म विद्या शब्दः प्रथमा विभक्तिः एकवचनं। एतेषु विशेषणं विषयेषु विशेष्यः। प्रियतमा विशेषणं अध्यात्म विद्या विशेष्यः। इमे प्रियाः अयमेषाम् अतिशयेन प्रियः प्रियतमः प्रियतमा। अध्यात्मस्य विद्या अध्यात्म विद्या। पर इन विषयों में उसकी अध्यात्म विद्या प्रियतम थी। यदा यदा सः मृगयायै वनमगच्छत् तदा तदा किमर्थमेते मृगाः हन्तव्या इति भूतदयया अद्रवत् तस्य हृदयम्। यदा अव्ययः सः सर्वनाम पुल्लिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। मृगयायै आकारान्तः स्त्रीलिंगः। मृगया शब्दः चतुर्थी विभक्तिः एकवचनं। वनम् अकारान्तः नपुंसकलिंग। वनशब्दः द्वितीया विभक्तिः एकवचनं। अगच्छत् गम्लरि गतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तदा अव्ययः किमर्थम् अव्ययः एते सर्वनाम पुल्लिंग एतत् शब्दः प्रथमा विभक्तिः बहुवचनं। मृगाः अकारान्तः पुल्लिंगः। मृगशब्दः प्रथमा विभक्तिः बहुवचनं। हन्तव्याः अकारान्तः पुल्लिंगः। हन्तव्यशब्दः प्रथमा विभक्तिः बहुवचनम्। इति अव्ययः भूतदयया आकारान्तः स्त्रीलिंगः। भूतदया शब्दः तृतीया विभक्तिः एकवचनं। अद्रवत् द्रुगतिस्थैर्ययोः धातुः लङ्लकार प्रथमपुरुषः एकवचनं। तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं। हृदयम् अकारान्तः नपुंसकलिंग। हृदयशब्दः प्रथमा विभक्तिः एकवचनम्। एते विशेषणं मृगाः विशेष्यः। हन्तव्याः विशेषणम्। मृग्यन्ते पशवः अस्याम् इति मृगया। तस्यै मृगयायै। हन्तुं योग्यः हन्तव्यः। ते हन्तव्याः। भूतेषु दया भूतदया। तया भूतदयया। जब जब वह शिकार के लिए वन गया तब तब किस लिए ये पशु मारने योग्य हैं ऐसा
उसका हृदय भूतदया से पिघल गया। कथंचित धनुषि संहितोपि बाणः प्रत्याहृतस्तेन। कथंचित अव्ययः धनुषि सकारान्तः नपुंसकलिंग धनुष शब्दः सप्तमी विभक्तिः एकवचनं संहितः अकारान्तः पुल्लिंगः संहित शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः बाणः अकारान्तः पुल्लिंगः बाणशब्दः प्रथमा विभक्तिः एकवचनं प्रत्याहृतः अकारान्तः पुल्लिंगः प्रत्याहृत शब्दः प्रथमा विभक्तिः एकवचनं तेन सर्वनाम पुल्लिंग तत्शब्दः तृतीया विभक्तिः एकवचनं। संहितः विशेषणं बाणः विशेष्यः प्रत्याहृतः विशेषणम। किसी प्रकार धनुष पर लगाया हुआ बाण भी उसके द्वारा हटा लिया गया। न च निक्षिप्तः पुनः पशुषु न अव्ययः च अव्ययः निक्षिप्तः अकारान्तः पुल्लिंगः निक्षिप्त शब्दः प्रथमा विभक्तिः एकवचनं पुनः अव्ययः पशुषु उकारान्तः पुल्लिंगः पशु शब्दः सप्तमी विभक्तिः बहुवचनम्। और फिर पशुओं पर नहीं छोड़ा। इत्थं बहुवारं विपिने नगरे वा विहरन् असौ दुःखितः अभवत् परदुःखेन। इत्थम् अव्ययः बहुवारम् अव्ययः विपिने अकारान्तः नपुंसकलिंग विपिन शब्दः सप्तमी विभक्तिः एकवचनं नगरे अकारान्तः नपुंसकलिंग नगर शब्दः सप्तमी विभक्तिः एकवचनं वा अव्ययः विहरन् तकारान्तः पुल्लिंगः विहरत् शब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं दुःखितः अकारान्तः पुल्लिंगः दुःखित शब्दः प्रथमा विभक्तिः एकवचनम् अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनं परदुःखेन अकारान्तः नपुंसकलिंग परदुःख शब्दः तृतीया विभक्तिः एकवचनम्। इस प्रकार बहुत बार जंगल में और नगर में घूमता हुआ वह दूसरों के दुख से दुखी हुआ। किमर्थं शरीरिणः दुःखम् अनुभवन्ति कथं च तस्य उपशमः भवेत् इत्यासीद् अनिशं चिन्ताकुलं तस्य मानसम्। किमर्थम् अव्ययः शरीरिणः नकारान्तः पुल्लिंगः शरीरिण शब्दः प्रथमा विभक्तिः बहुवचनं दुःखम् अकारान्तः नपुंसकलिंग दुःख शब्दः द्वितीया विभक्तिः एकवचनम् अनुभवन्ति अनुपूर्वक भूसत्तायां धातुः लट्लकार प्रथमपुरुषः बहुवचनं कथम् अव्ययः च अव्ययः तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनम् उपशमः अकारान्तः पुल्लिंगः उपशम शब्दः प्रथमा विभक्तिः एकवचनं भवेत् भूसत्तायां धातुः विधिलिङ्गलकार प्रथमपुरुषः एकवचनम् इति अव्ययः आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनम् अनिशम् अकारान्तः नपुंसकलिंग अनिश शब्दः प्रथमा विभक्तिः एकवचनं चिन्ताकुलम् अकारान्तः नपुंसकलिंग चिन्ताकुल शब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं मानसम् अकारान्तः नपुंसकलिंग मानस शब्दः प्रथमा विभक्तिः एकवचनम्। शरीरमस्यास्तीति शरीरी ते शरीरिणः चिंतया आकुलम चिंताकुलम। किस लिए ये शरीरधारी दुख का अनुभव करते हैं, कैसे उसका उपशम होवे, ऐसे उसका मन रात दिन चिंताकुल था। 18 वर्षीयस्य सिद्धार्थस्य विवाहः पित्रा सम्पादितः। 18 वर्षीयस्य अकारान्तः पुल्लिंगः 18 वर्षीय शब्दः षष्ठी विभक्तिः एकवचनं सिद्धार्थस्य अकारान्तः पुल्लिंगः सिद्धार्थ शब्दः षष्ठी विभक्तिः एकवचनं विवाहः अकारान्तः पुल्लिंगः विवाह शब्दः प्रथमा विभक्तिः एकवचनं पित्रा ऋकारान्तः पुल्लिंगः पितृशब्दः तृतीया विभक्तिः एकवचनं सम्पादितः अकारान्तः पुल्लिंगः सम्पादित शब्दः प्रथमा विभक्तिः एकवचनम्। 18 वर्षीयस्य विशेषणं सिद्धार्थस्य विशेष्यः। 8 च 10 च 18 18 वर्षाणि संजातानि अस्य सः 18 वर्षीयः तस्य 18 वर्षीयस्य। 18 वर्ष के सिद्धार्थ का विवाह पिता के द्वारा संपादित किया गया।
यशोधरा नाम तस्य पत्नी सुशीला सुरूपा च आसीत्। यशोधरा आकारान्तः स्त्रीलिङ्गः यशोधरा शब्दः प्रथमा विभक्तिः एकवचनं। नाम नकारान्तः नपुंसकलिङ्गः नामन शब्दः प्रथमा विभक्तिः एकवचनं। तस्य सर्वनामपुल्लिङ्गः तत् शब्दः षष्ठी विभक्तिः एकवचनं। पत्नी ईकारान्तः स्त्रीलिङ्गः पत्नी शब्दः प्रथमा विभक्तिः एकवचनं। सुशीला आकारान्तः स्त्रीलिङ्गः सुशीला शब्दः प्रथमा विभक्तिः एकवचनं। सुरूपा आकारान्तः स्त्रीलिङ्गः सुरूपा शब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः आसीत् असभुवि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। सुशीला सुरूपा विशेषणे यशोधरा विशेष्यः। सुष्ठुशीलं यस्याः सा सुशीला सुष्ठुरूपं यस्याः सा सुरूपा। यशोधरा नाम की उसकी पत्नी सुशील और सुंदर रूप वाली थी। नववर्षानन्तरं तयोः पुत्ररत्नम् अजायत। नववर्षानन्तरम् अव्ययः तयोः सर्वनामपुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः द्विवचनं। पुत्ररत्नम् अकारान्तः नपुंसकलिङ्ग पुत्ररत्न शब्दः प्रथमा विभक्तिः एकवचनम्। अजायत जनि प्रादुर्भावे धातुः लङ् लकार प्रथमपुरुषः एकवचनं। नववर्षाणाम् अनन्तरं नववर्षानन्तरं 9 वर्ष पश्चात उन दोनों का पुत्र रत्न हुआ। महान आसीत् तस्य जन्मोत्सवः। महान तकारान्तः पुल्लिङ्गः महत् शब्दः प्रथमा विभक्तिः एकवचनम्। आसीत् असभुवि धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तस्य सर्वनामपुल्लिङ्गः तत् शब्दः षष्ठी विभक्तिः एकवचनं। जन्मोत्सवः अकारान्तः पुल्लिङ्गः जन्मोत्सव शब्दः प्रथमा विभक्तिः एकवचनं। महान विशेषणं जन्मोत्सवः विशेष्यः। उसका जन्मोत्सव महान था। संतुष्टाश्च सर्वे प्रजाजना तेन। संतुष्टाः अकारान्तः पुल्लिङ्गः सन्तुष्ट शब्दः प्रथमा विभक्तिः बहुवचनं। च अव्ययः सर्वे सर्वनामपुल्लिङ्गः सर्वशब्दः प्रथमा विभक्तिः बहुवचनं। प्रजाजनाः अकारान्तः पुल्लिङ्गः प्रजाजन शब्दः प्रथमा विभक्तिः बहुवचनं। तेन सर्वनामपुल्लिङ्गः तत् शब्दः तृतीया विभक्तिः एकवचनं। सारे प्रजाजन उससे संतुष्ट थे। आनन्दस्य परां कोटिम् अभजत तदा नृपकुलम्। आनन्दस्य अकारान्तः पुल्लिङ्गः आनन्दशब्दः षष्ठी विभक्तिः एकवचनं। परां आकारान्तः स्त्रीलिङ्गः परा शब्दः द्वितीया विभक्तिः एकवचनं। कोटिम् इकारान्तः स्त्रीलिङ्गः कोटिशब्दः द्वितीया विभक्तिः एकवचनम्। अभजत भजसेवायां धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तदा अव्ययः नृपकुलम् अकारान्तः नपुंसकलिङ्गः नृपकुलशब्दः प्रथमा विभक्तिः एकवचनं। परां विशेषणं कोटिं विशेष्यः। नृपस्य कुलम नृपकुलम। तब राजपरिवार बहुत आनंद का सेवन किया, किंतु सिद्धार्थ सदा अंतर्दृष्टि समभावेन दिनान्यनयत। किंतु अव्ययः सिद्धार्थ अकारान्तः पुल्लिङ्गः सिद्धार्थ शब्दः प्रथमा विभक्तिः एकवचनं। सदा अव्ययः अंतर्दृष्टि इकारान्तः पुल्लिङ्गः अंतर्दृष्टि शब्दः प्रथमा विभक्तिः एकवचनं। समभावेन अकारान्तः पुल्लिङ्गः समभाव शब्दः तृतीया विभक्तिः एकवचनं। दिनानि अकारान्तः नपुंसकलिङ्ग दिन शब्दः द्वितीया विभक्तिः बहुवचनम्। अनयत णीय प्रापणे धातुः लङ् लकार प्रथमपुरुषः एकवचनम्। अंतःदृष्टिः यस्य स अंतर्दृष्टिः। किंतु सिद्धार्थ सदा अंतर्दृष्टि वाला और समभाव से दिनों को व्यतीत किया। अथैकस्यां निशायां स्वप्ने असौ क्रमेण अपश्यत् गलितांगं वृद्धजनं रोगग्रस्तं पुरुषं गतप्राणं नरं स्थितप्रज्ञं मुनिं च। अथ अव्ययः एकस्यां सर्वनाम स्त्रीलिंग एक शब्दः सप्तमी विभक्तिः एकवचनं। निशायाम् आकारान्तः स्त्रीलिंगः निशा शब्दः सप्तमी विभक्तिः एकवचनं। स्वप्ने अकारान्तः पुल्लिंगः स्वप्न शब्दः सप्तमी विभक्तिः एकवचनम्। असौ सर्वनाम पुल्लिंग अदस् शब्दः प्रथमा विभक्तिः एकवचनं। क्रमेण अकारान्तः पुल्लिंगः क्रम शब्दः तृतीया विभक्तिः एकवचनम्। अपश्यत्
दृशिर् प्रेक्षणे धातुः लङ् लकार प्रथमपुरुषः एकवचनं गलिताङ्गम् अकारान्तः पुल्लिङ्गः गलिताङ्गशब्दः द्वितीया विभक्तिः एकवचनं वृद्धजनम् अकारान्तः पुल्लिङ्गः वृद्धजनशब्दः द्वितीया विभक्तिः एकवचनं रोगग्रस्तम् अकारान्तः पुल्लिङ्गः रोगग्रस्तशब्दः द्वितीया विभक्तिः एकवचनं पुरुषम् अकारान्तः पुल्लिङ्गः पुरुषशब्दः द्वितीया विभक्तिः एकवचनं गतप्राणम् अकारान्तः पुल्लिङ्गः गतप्राणशब्दः द्वितीया विभक्तिः एकवचनं नरम् अकारान्तः पुल्लिङ्गः नरशब्दः द्वितीया विभक्तिः एकवचनं स्थितप्रज्ञम् अकारान्तः पुल्लिङ्गः स्थितप्रज्ञशब्दः द्वितीया विभक्तिः एकवचनं मुनिम् इकारान्तः पुल्लिङ्गः मुनिशब्दः द्वितीया विभक्तिः एकवचनं च अव्ययः। एकस्यां विशेषणं निशायां विशेष्यः गलिताङ्गं विशेषणं वृद्धजनं विशेष्यः रोगग्रस्तं विशेषणं पुरुषं विशेष्यः गतप्राणं विशेषणं नरं विशेष्यः स्थितप्रज्ञं विशेषणं मुनिं विशेष्यः। गलितानि अंगानि यस्य सः गलिताङ्गः तं गलिताङ्गं वृद्धश्चासौ जनश्च वृद्धजनः तं वृद्धजनं रोगैः ग्रस्तः रोगग्रस्तः तं रोगग्रस्तं गताः प्राणाः यस्य सः गतप्राणः तं गतप्राणं स्थिता प्रज्ञा यस्य सः स्थितप्रज्ञः तं स्थितप्रज्ञम्। एक रात्रि में वह स्वप्न में क्रम से गले हुए अंग वाले वृद्ध को, रोगग्रस्त पुरुष को, मरे हुए मनुष्य को और स्थितप्रज्ञ मुनि को देखा। तदा दैवी वाणी च एवं अंतः प्रादुरासीत्। तदा अव्ययः दैवी ईकारान्तः स्त्रीलिङ्गः दैवी शब्दः प्रथमा विभक्तिः एकवचनं वाणी ईकारान्तः स्त्रीलिङ्गः वाणी शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः एवं अव्ययः अन्तः अव्ययः प्रादुः अव्ययः आसीत् असभुवि धातुः लङ्लकार प्रथमपुरुषः एकवचनं दैवी विशेषणं वाणी विशेष्यः। तब दैवी वाणी अंदर प्रकाशित हुआ। सखे सिद्धार्थ एषु दशानां प्रथमत्रिकेषु दुःखमेव भोक्तव्यं मर्त्येन। सखे इकारान्तः पुल्लिङ्गः सखे शब्दः संबोधन प्रथमा विभक्तिः एकवचनं सिद्धार्थ अकारान्तः पुल्लिङ्गः सिद्धार्थशब्दः संबोधन प्रथमा विभक्तिः एकवचनं एषु सर्वनाम नपुंसकलिङ्ग एतत् शब्दः सप्तमी विभक्तिः बहुवचनं दशानाम् आकारान्तः स्त्रीलिङ्गः दशा शब्दः षष्ठी विभक्तिः बहुवचनं प्रथमत्रिकेषु अकारान्तः नपुंसकलिङ्ग प्रथमत्रिकशब्दः सप्तमी विभक्तिः बहुवचनं दुःखम् अकारान्तः नपुंसकलिङ्ग दुःखशब्दः प्रथमा विभक्तिः एकवचनम् एव अव्ययः भोक्तव्यम् अकारान्तः नपुंसकलिङ्ग भोक्तव्यशब्दः प्रथमा विभक्तिः एकवचनं मर्त्येन अकारान्तः पुल्लिङ्गः मर्त्यशब्दः तृतीया विभक्तिः एकवचनं। हे मित्र सिद्धार्थ अवस्थाओं के इन प्रथम तीनों में मनुष्य के द्वारा दुख ही भोगा जाना चाहिए। तस्योपशमस्तु भवेत् तुरीयायां दशायां तस्य सर्वनाम नपुंसकलिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनम् उपशमः अकारान्तः पुल्लिङ्गः उपशमशब्दः प्रथमा विभक्तिः एकवचनं तु अव्ययः भवेत् भूसत्तायां धातुः विधिलिङ्गलकार प्रथमपुरुषः एकवचनं तुरीयायाम् आकारान्तः स्त्रीलिङ्गः तुरीया शब्दः सप्तमी विभक्तिः एकवचनं दशायाम् आकारान्तः स्त्रीलिङ्गः दशा शब्दः सप्तमी विभक्तिः एकवचनं तुरीयायां विशेषणं दशायां विशेष्यः। उसका उपशम तो चतुर्थ अवस्था में ही होवे। ततः यदुचितं तत् क्रियताम् इति तथा अव्ययः यत् सर्वनाम नपुंसकलिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनम् उचितम् आकारान्तः नपुंसकलिङ्ग उचित शब्दः प्रथमा विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं क्रियताम् डुक्रियकरणे धातुः लोट्लकार प्रथमपुरुषः एकवचनम्। उसके बाद जो उचित है वह किया जाना चाहिए ऐसा। अनेन स्वप्नेन व्यग्रचित्तः सिद्धार्थः दिनमेकं प्रासादे कथञ्चिन् नीतवान्। अनेन
सर्वनाम पुल्लिंग इदं शब्दः तृतीया विभक्तिः एकवचनं स्वप्नेन अकारान्तः पुल्लिङ्गः स्वप्नशब्दः तृतीया विभक्तिः एकवचनं व्यग्रचित्तः अकारान्तः पुल्लिङ्गः व्यग्रचित्तशब्दः प्रथमा विभक्तिः एकवचनं सिद्धार्थः अकारान्तः पुल्लिङ्गः सिद्धार्थशब्दः प्रथमा विभक्तिः एकवचनं दिनम् अकारान्तः नपुंसकलिङ्गः दिनशब्दः द्वितीया विभक्तिः एकवचनम् एकं सर्वनाम नपुंसकलिङ्ग एकशब्दः द्वितीया विभक्तिः एकवचनं प्रासादे अकारान्तः पुल्लिङ्गः प्रासादशब्दः सप्तमे विभक्तिः एकवचनं कथञ्चित् अव्ययः नीतवान् तकारान्तः पुल्लिङ्गः नीतवत् शब्दः प्रथमा विभक्तिः एकवचनम् अनेन विशेषणं स्वप्नेन विशेष्यः व्यग्रचित्तः विशेषणं सिद्धार्थः विशेष्यः एकं विशेषणं दिनं विशेष्यः व्यग्रं चित्तं यस्य सह व्यग्रचित्तः। इस स्वप्न से व्यग्रचित्त सिद्धार्थ किसी प्रकार एक दिन भवन में एक दिन को व्यतीत किया। अपरस्यां रात्र्यां स गृहान् निरगच्छत् सुप्तेषु आप्तजनेषु। अपरस्यां आकारान्तः स्त्रीलिङ्गः अपरा शब्दः सप्तमी विभक्तिः एकवचनं रात्र्याम् ईकारान्तः स्त्रीलिङ्गः रात्रिशब्दः इकारान्तः स्त्रीलिङ्गः रात्रिशब्दः सप्तमी विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्गः तत्शब्दः प्रथमा विभक्तिः एकवचनं गृहात् अकारान्तः नपुंसकलिङ्गः गृहशब्दः पञ्चमी विभक्तिः एकवचनं निरगच्छत् निर्पूर्वक गम्भीरगतौ धातुः लङ्लकार प्रथमपुरुषः एकवचनं सुप्तेषु अकारान्तः पुल्लिङ्गः सुप्तशब्दः सप्तमी विभक्तिः बहुवचनम् आप्तजनेषु अकारान्तः पुल्लिङ्गः आप्तजनशब्दः सप्तमी विभक्तिः बहुवचनम् अपरस्यां विशेषणं रात्र्यां विशेष्यः सुप्तेषु विशेषणम् आप्तजनेषु विशेष्यः आप्तश्चासौ जनश्च आप्तजनः तेषु आप्तजनेषु। दूसरी रात्रि में वह आप्तजनों के सो जाने पर परिवारजनों के सो जाने पर घर से निकला। तपोतपच्च दूरस्थे अरण्ये। तपः सकारान्तः नपुंसकलिङ्गः तपः शब्दः द्वितीया विभक्तिः एकवचनम् अतपत् तपसन्तापे धातुः लङ्लकार प्रथमपुरुषः एकवचनं च अव्ययः दूरस्थे अकारान्तः नपुंसकलिङ्गः दूरस्थशब्दः सप्तमी विभक्तिः एकवचनम् अरण्ये अकारान्तः नपुंसकलिङ्गः अरण्यशब्दः सप्तमी विभक्तिः एकवचनं दूरस्थे विशेषणम् अरण्ये विशेष्यः दूरे तिष्ठति इति दूरस्थं तस्मिन् दूरस्थे। दूर में स्थित जंगल में तप किया। 10 वर्षपर्यन्तं तेन सेविताः कतिचित् सिद्धाः। 10 वर्षपर्यन्तम् अव्ययः तेन सर्वनामपुल्लिङ्गः तत्शब्दः तृतीया विभक्तिः एकवचनं सेविताः अकारान्तः पुल्लिङ्गः सेवितशब्दः प्रथमा विभक्तिः बहुवचनं कतिचित् अव्ययः सिद्धाः अकारान्तः पुल्लिङ्गः सिद्धशब्दः प्रथमा विभक्तिः बहुवचनं सेविताः विशेषणं सिद्धाः विशेष्यः। 10 वर्ष पर्यंत उसके द्वारा कुछ सिद्ध सेवित किए गए। अभ्यस्तम च आत्मज्ञानम अभ्यस्तम अकारान्तः नपुंसकलिङ्गः अभ्यस्तशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः आत्मज्ञानम अकारान्तः नपुंसकलिङ्गः आत्मज्ञानशब्दः प्रथमा विभक्तिः एकवचनं और आत्मज्ञान का अभ्यास किया गया। ततः विदितवेद्यः असौ बुद्ध इति प्रथितो अभवत्। ततः अव्ययः विदितवेद्यः अकारान्तः पुल्लिङ्गः विदितवेद्यशब्दः प्रथमा विभक्तिः एकवचनम् असौ सर्वनामपुल्लिङ्गः अदस् शब्दः प्रथमा विभक्तिः एकवचनं बुद्धः अकारान्तः पुल्लिङ्गः बुद्धशब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः प्रथितः अकारान्तः पुल्लिङ्गः प्रथितशब्दः प्रथमा विभक्तिः एकवचनम् अभवत्। भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। असौ विदितवेद्यः विशेषणे बुद्धः विशेष्यः प्रथितः विशेषणम्। विदितं वेद्यं येन सः विदितवेद्यः
उसके बाद वह बुद्ध विदित वेद्य ऐसा प्रसिद्ध हुआ। अचिराच्च जनानां पूजास्थानम अजायत। अचिरात् अव्ययः च अव्ययः जनानाम् अकारान्तः पुल्लिङ्गः जनशब्दः षष्ठी विभक्तिः बहुवचनं पूजास्थानम् अकारान्तः नपुंसकलिङ्गः पूजास्थानशब्दः प्रथमा विभक्तिः एकवचनम् अजायत जनि प्रादुर्भावे धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। शीघ्र ही लोगों का पूजा स्थान हुआ। अमुना बुद्धेन तदनन्तरं स्वानुभवो लोकेभ्यः निवेदितः। अमुना सर्वनाम पुल्लिंग अदस् शब्दः तृतीया विभक्तिः एकवचनं बुद्धेन अकारान्तः पुल्लिङ्गः बुद्ध शब्दः तृतीया विभक्तिः एकवचनं तदनन्तरम् अव्ययः स्वानुभवः अकारान्तः पुल्लिङ्गः स्वानुभव शब्दः प्रथमा विभक्तिः एकवचनं लोकेभ्यः अकारान्तः पुल्लिङ्गः लोकशब्दः चतुर्थी विभक्तिः बहुवचनं निवेदितः अकारान्तः पुल्लिङ्गः निवेदितशब्दः प्रथमा विभक्तिः एकवचनम्। अमुना विशेषणं बुद्धेन विशेष्यः। उस बुद्ध के द्वारा उसके बाद उस बुद्ध के द्वारा अपना अनुभव लोक से निवेदित किया गया। धर्मतत्वानि च निरूपितानि। धर्मतत्वानि अकारान्तः नपुंसकलिङ्ग धर्मतत्वशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः निरूपितानि अकारान्तः नपुंसकलिङ्ग निरूपितशब्दः प्रथमा विभक्तिः बहुवचनम्। और धर्मतत्व निरूपित किए गए। निष्फलं यज्ञकर्म वर्णभेदाः निराधाराश्च इति तेन प्रदर्शितौ सनातनधर्मस्य दोषौ। निष्फलम् अकारान्तः नपुंसकलिङ्ग निष्फल शब्दः प्रथमा विभक्तिः एकवचनं यज्ञकर्म नकारान्तः नपुंसकलिङ्ग यज्ञकर्म शब्दः प्रथमा विभक्तिः एकवचनं वर्णभेदाः अकारान्तः पुल्लिङ्गः वर्णभेदशब्दः प्रथमा विभक्तिः बहुवचनं निराधाराश्च अकारान्तः पुल्लिङ्गः निराधारशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः इति अव्ययः तेन सर्वनाम पुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं प्रदर्शितौ अकारान्तः पुल्लिङ्गः प्रदर्शितशब्दः प्रथमा विभक्तिः बहुवचनं सनातनधर्मस्य अकारान्तः पुल्लिङ्गः सनातनधर्मशब्दः षष्ठी विभक्तिः एकवचनं दोषौ अकारान्तः पुल्लिङ्गः दोषशब्दः प्रथमा विभक्तिः द्विवचनं। निर्गतं फलं यस्मात् तत् निष्फलं। यज्ञस्य कर्म यज्ञकर्म वर्णस्य भेदः वर्णभेदः ते वर्णभेदाः। निर्गतः आधारो यस्मात् सः निराधारः ते निराधाराः। सनातनश्चासो धर्मश्च सनातनधर्मः तस्य सनातनधर्मस्य। यज्ञ कर्म निष्फल है और वर्णभेद निराधार है, ऐसा उसके द्वारा सनातन धर्म के दोष दिखलाए गए। सत्यनिष्ठा भूतदया सदाचारः संसारत्यागश्चेति निर्दिष्टानि चत्वारि स्वधर्मस्य तत्वानि। सत्यनिष्ठा आकारान्तः स्त्रीलिङ्गः सत्यनिष्ठा शब्दः प्रथमा विभक्तिः एकवचनं। भूतदया आकारान्तः स्त्रीलिङ्गः भूतदया शब्दः प्रथमा विभक्तिः एकवचनं। सदाचारः अकारान्तः पुल्लिङ्गः सदाचार शब्दः प्रथमा विभक्तिः एकवचनं। संसारत्यागः अकारान्तः पुल्लिङ्गः संसारत्यागशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः इति अव्ययः। निर्दिष्टानि अकारान्तः नपुंसकलिङ्ग निर्दिष्टशब्दः प्रथमा विभक्तिः बहुवचनं चत्वारि। नपुंसकलिङ्ग चतुर्शब्दः प्रथमा विभक्तिः बहुवचनं। स्वधर्मस्य अकारान्तः पुल्लिङ्गः स्वधर्मशब्दः षष्ठी विभक्तिः एकवचनं। तत्त्वानि अकारान्तः नपुंसकलिङ्ग तत्त्वशब्दः प्रथमा विभक्तिः बहुवचनं। सत्यनिष्ठा सत्यनिष्ठा भूतेषु दया भूतदया। सतामाचारः सदाचारः संसारस्य त्यागः संसारत्यागः। सत्यनिष्ठा भूतदया सदाचार संसार त्याग, ऐसे अपने धर्म के चार तत्व दिखलाए गए। लौकिक्या पाली भाषया भगवान बुद्ध एवं उपादिशत्। लौकिक्या
ईकारान्तः स्त्रीलिङ्गः लौकिकी शब्दः तृतीया विभक्तिः एकवचनं पालीभाषया आकारान्तः स्त्रीलिङ्गः पालीभाषाशब्दः तृतीया विभक्तिः एकवचनं भगवान् तकारान्तः पुल्लिङ्गः भगवत् शब्दः प्रथमा विभक्तिः एकवचनं बुद्धः अकारान्तः पुल्लिङ्गः बुद्धशब्दः प्रथमा विभक्तिः एकवचनम् एवम् अव्ययः उपादिशत् उपपूर्वक दिश अतिसर्जने धातुः लङ्लकार प्रथमपुरुषः एकवचनं लौकिक्या विशेषणं पालीभाषया विशेष्यः भगवान् विशेषणं बुद्धः विशेष्यः। लौकिक पाली भाषा के द्वारा भगवान बुद्ध ऐसा उपदेश दिया। तस्मात् सामान्यैर्जनैः सोत्साहं स्वीकृतस्तस्य धर्मः। तस्मात् सर्वनाम नपुंसकलिंग तत्शब्दः पंचमी विभक्तिः एकवचनं सामान्यैः अकारान्तः पुल्लिङ्गः सामान्य शब्दः तृतीया विभक्तिः बहुवचनं जनैः अकारान्तः पुल्लिङ्गः जनशब्दः तृतीया विभक्तिः एकवचनं सोत्साहम् अव्ययः स्वीकृतः अकारान्तः पुल्लिङ्गः स्वीकृतशब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत्शब्दः षष्ठी विभक्तिः एकवचनं धर्मः अकारान्तः पुल्लिङ्गः धर्मशब्दः प्रथमा विभक्तिः एकवचनं सामान्यैः विशेषणं जनैः विशेष्यः स्वीकृतः विशेषणं धर्मः विशेष्यः। उत्साहेन सह सोत्साहम् उससे सामान्य जनों के द्वारा उसका धर्म उत्साह के साथ स्वीकृत किया गया। संस्कृतज्ञाः पंडिताः प्रथमं तमवारुन्धन्। संस्कृतज्ञाः अकारान्तः पुल्लिङ्गः संस्कृतज्ञ शब्दः प्रथमा विभक्तिः बहुवचनं पंडिताः अकारान्तः पुल्लिङ्गः पंडितशब्दः प्रथमा विभक्तिः बहुवचनं प्रथमम् अकारान्तः नपुंसकलिङ्गः प्रथमशब्दः प्रथमा विभक्तिः एकवचनं तं सर्वनाम पुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनं अवारुन्धन् अवपूर्वक रुधिर आवरणे धातुः लङ् लकार प्रथमपुरुषः बहुवचनं संस्कृतज्ञाः विशेषणं पंडिताः विशेष्यः। संस्कृतं जानाति इति संस्कृतज्ञः ते संस्कृतज्ञाः पंडा संजाता अस्य इति पंडितः ते पंडिताः। संस्कृतज्ञ पंडित पहले उसका विरोध किए उसको रोके परम पश्चात राजाश्रयं लब्ध्वा विविधेषु देशेषु सधर्मो विस्तारमलभत। परम अव्ययः पश्चात अव्ययः राजाश्रयम् अकारान्तः पुल्लिङ्गः राजाश्रय शब्दः द्वितीया विभक्तिः एकवचनं लब्ध्वा अव्ययः विविधेषु अकारान्तः पुल्लिङ्गः विविधशब्दः सप्तमी विभक्तिः बहुवचनं देशेषु अकारान्तः पुल्लिङ्गः देशशब्दः सप्तमी विभक्तिः बहुवचनं सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं धर्मः अकारान्तः पुल्लिङ्गः धर्मशब्दः प्रथमा विभक्तिः एकवचनं विस्तारम् अकारान्तः पुल्लिङ्गः विस्तारशब्दः द्वितीया विभक्तिः एकवचनम् अलभत। दुलभश् प्राप्तो धातुः लङ् लकार प्रथमपुरुषः एकवचनं विविधेषु विशेषणं देशेषु विशेष्यः सः विशेषणं धर्मः विशेष्यः। राज्यः आश्रयः राजाश्रयः तं राजाश्रयम् पर बाद में राजाश्रय को प्राप्त होकर विविध देशों में वह धर्म विस्तार को प्राप्त किया। सोयं धर्म प्रवर्तकः शाक्यमुनिर् वयसः 80तमे अब्दे जड़देहम् उत्सृज्य संप्राप्तः निर्वाणम्। सः सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनम् अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं धर्म प्रवर्तकः अकारान्तः पुल्लिङ्गः धर्म प्रवर्तक शब्दः प्रथमा विभक्तिः एकवचनं शाक्यमुनिः इकारान्तः पुल्लिङ्गः शाक्यमुनिशब्दः प्रथमा विभक्तिः एकवचनं वयसः सकारान्तः नपुंसकलिङ्ग वयस् शब्दः षष्ठी विभक्तिः एकवचनं 80तमे अकारान्तः पुल्लिङ्गः 80तम शब्दः सप्तमी विभक्तिः एकवचनं अब्दे अकारान्तः पुल्लिङ्गः अब्दशब्दः सप्तमी विभक्तिः एकवचनं जड़देहम् अकारान्तः पुल्लिङ्गः जड़देह शब्दः द्वितीया विभक्तिः एकवचनं उत्सृज्य अव्ययः संप्राप्तः अकारान्तः पुल्लिङ्गः संप्राप्त शब्दः प्रथमा विभक्तिः एकवचनं निर्वाणम् अकारान्तः पुल्लिङ्गः निर्वाण शब्दः द्वितीया विभक्तिः एकवचनं सः अयं धर्म प्रवर्तकः विशेषणानि शाक्यमुनिः विशेष्यः 80तमे
विशेषणम अब्दे विशेष्यः। धर्मस्य प्रवर्तकः धर्मप्रवर्तकः। शाक्यश्चासौ मुनिश्च शाक्यमुनिः। जडश्चासौ देहश्च जडदेहः तं जडदेहम्। वह यह धर्म प्रवर्तक शाक्य मुनि आयु के 80वें साल में जड़ देह को, जड़ शरीर को छोड़कर मोक्ष को प्राप्त हुआ। इति षड्विंशः पाठः।